ॐ आपो देवीः देवीर्बृहतीः बृहतीर्विश्वशम्भुवः विश्वशम्भुवो यत् विश्वशम्भुव इति विश्वा शम्भुवः यदेतत् एतद्यजुः यजुर्ना न ब्रूयात् ब्रूयात् दिव्याः दिव्या आपः आपोशान्ताः अशान्ता इमं लोकमा आगच्छेयुः गच्छेयुरापः आपो देवीः देवीर्बृहतीः बृहतीर्विश्वशम्भुवः विश्वशम्भुव इति विश्वा शम्भुवः इत्याह आहास्मै अस्मा एवैनाः एना लोकाय शमयति तस्मात् शान्ता इमं लोकमा आगच्छन्ति द्यावा पृथिवी इति द्यावा पृथिवी इत्याह द्यावा पृथिव्योर्हि द्यावा पृथिव्योरिति द्यावा पृथिव्योः हि यज्ञ उर्वन्तरिक्षमिति इत्याह अन्तरिक्षे हि यज्ञो बृहस्पतिर्नः नो हविषा वृधात्विति इत्याह ब्रह्मा वै देवानां ब्रह्मणैव अस्मै अवरुन्धे विधेरिति यज्ञस्थाणुमेवेत् यज्ञस्थाणुमिति यज्ञस्थाणुम् अच्छेत् वृधात्विति इत्याह यज्ञस्थाणुमेव यज्ञस्थाणुमिति यज्ञस्थाणुम् एव परिवृणक्ति प्रजापतिर्यज्ञम् प्रजापतिरिति प्रजापतिः यज्ञमसृजत सः अस्मात् सृष्टः पराङ्गैः प्रयजुः यजुरव्लीनात् सामतं तमृग उदयच्छद
अयच्छद्यत् उदयच्छत् उदयच्छत्तत् उदयच्छदित्युत् अयच्छत् तदौद्ग्रहणस्य औद्ग्रहणस्योद्ग्रहणत्वम् औद्ग्रहणस्येत्योद्ग्रहणस्य औद्ग्रहणत्वमृचा औद्ग्रहणत्वमित्योद्ग्रहणत्वम् ऋचा जुहोति जुहोति यज्ञस्य यज्ञस्योद्यत्यै उद्यत्या अनुष्टुपे उद्यत्या इत्युत् यत्यै अनुष्टुप्छन्दसाम् अनुष्टुविद्यनोस्तुप् छन्दसामुत् उदयच्छत् अयच्छदिति इत्याहुः आहुस्तस्मात् तस्मादनुष्टुभा अनुष्टुभा जुहोति अनुष्टुभेत्यनोस्तुभा जुहोति यज्ञस्य यज्ञस्योद्यत्यै उद्यत्यै द्वादश उद्यत्या इत्युत् यत्यै द्वादश वात्सबन्धानि वात्सबन्धान्युत् वात्सबन्धानीति वात्सबन्धानि उदयच्छन् अयच्छन्निति इत्याहुः आहुस्तस्मात् तस्मात् द्वादशभिः द्वादशभिर्वात्सबन्धविदः द्वादशभिरिति द्वादशभिः वात्सबन्धविदो दीक्षयन्ति वात्सबन्धविद इति वात्सबन्धविदः दीक्षयन्ति सा वै वा एषा एषत् अरुगनुष्टुग् अनुष्टुग्वाग् अनुष्टुगित्यनोस्तुग् वागनुष्टुग् अनुष्टुग्यत् अनुष्टुगित्यनोस्तुग् यदेतया एतयच्चा रचा दीक्षयति दीक्षयति वाचा वाचैव एवैनम् एनमु सर्वया सर्वया दीक्षयति दीक्षयति विश्वे विश्वे देवस्य देवस्य नेतुः नेतुरिति इत्याह आह सावित्री सावित्र्येतेन एतेन मर्तः मर्तो वृणीत वृणीत सख्यम् सख्यमिति इत्याह आह पितृदेवत्या पितृदेवत्यैतेन पितृदेवत्येति पितृदेवत्या एतेन विश्वे विश्वे रायः राय इषुध्यसि इषुध्यसीति इत्याह आह वैश्वदेवी वैश्वदेव्येतेन वैश्वदेवीति वैश्वदेवी एतेन द्युम्नम् द्युम्नम् वृणीत वृणीत पुष्यसे पुष्यस इति इत्याह आह पौष्णी पौष्ण्येतेन एतेन सा सा वै वा एषा सर्वदेवत्या सर्वदेवत्या यत् सर्वदेवत्येति सर्वा देवत्या यदेतया एतयच्चा रचा दीक्षयति दीक्षयति सर्वाभिः सर्वाभिरेव एवैनम् एनम् देवताभिः देवताभिर्दीक्षयति
दीक्षयति सप्ताक्षरम् सप्ताक्षरम् प्रथमम् सप्ताक्षरमिति सप्ता अक्षरम् प्रथमम् पदम् पदमष्टाक्षराणि अष्टाक्षराणि त्रीणि अष्टाक्षराणीत्यष्टा अक्षराणि त्रीणि यानि यानि त्रीणि त्रीणि तानि तान्यष्टौ अष्टौ उपयन्ति यन्ति यानि यानि चत्वारि चत्वारि तानि तान्यष्टौ अष्टौ यदष्टाक्षरा अष्टाक्षरा तेन अष्टाक्षरेत्यष्टा अक्षरा तेन गायत्री गायत्री यदेकादशाक्षरा एकादशाक्षरा तेष्टुक् एकादशाक्षरेत्येकादश अक्षरा तेन त्रिष्टुक् त्रिष्टुक्यत् यद्वादशाक्षरा द्वादशाक्षरा तेन द्वादशाक्षरेति द्वादश अक्षरा तेन जगति जगति सा सा वै वा एषा एषत् सर्वाणि सर्वाणि छन्दागुंसि छन्दागुंसि यत् यदेतया एतयच्चा ऋचा दीक्षयति दीक्षयति सर्वेभिः सर्वेभिरेव एवैनम् एनम् छन्दोभिः छन्दोभिर्दीक्षयति छन्दोभिरिति छन्दःभिः दीक्षयति सप्ताक्षरम् सप्ताक्षरम् प्रथमम् सप्ताक्षरमिति सप्ता अक्षरम् प्रथमम् पदम् पदगम् सप्तपदा सप्तपदा शक्वरी सप्तपदेति सप्तपदा शक्वरी पशवः पशवः शक्वरी शक्वरी पशून् पशूनेव एवावा अवरुन्धे रुन्ध एकस्मात् एकस्मादक्षरात् अक्षरादाप्तम् अनाप्तम् प्रथमम् प्रथमम् पदम् पदम् तस्मात् तस्माद्यत् यद्वाचः वाचोनाप्तम् अनाप्तम् तत् तन्मनुष्याः मनुष्या उपजीवन्ति जीवन्ति पूर्णया पूर्णया जुहोति जुहोति पूर्णः पूर्ण इव हि प्रजापतिः प्रजापतिः प्रजापतेः प्रजापतिरिति प्रजापतिः प्रजापतेराप्त्यै प्रजापतेरिति प्रजापतेः आप्त्यै न्योनया न्योनया जुहोति न्योनयेति ऊनया जुहोति न्योनात् न्योनाद्धि न्योनादिति ऊनात् प्रजापतिः प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत प्रजानाम् प्रजानागुम् सृष्ट्यै प्रजानामिति प्रजानाम् सृष्ट्या इति सृष्ट्यै सामे वै सामे वै देवेभ्यः देवेभ्यो यज्ञाय यज्ञायाधिष्ठमाने अधिष्ठमाने कृष्णः अधिष्ठमाने इत्यधिष्ठमाने विष्णोरूपम्
रूपम् कृत्वा कृत्वा वक्रम्य अपक्रम्यातिष्ठताम् अपक्रम्येत्यपाक्रम्य अतिष्ठतान्ते ते मन्यन्त अमन्यन्त यम् वै वा इमे उपावत्स्यतः उपावत्स्यतः सः उपावत्स्यत इत्युपावत्स्यतः स इदम् भविष्यतीति इति ते उपामन्त्रयन्त अमन्त्रयन्त ते अहोरात्रयोः ते अहोरात्रयोर्महिमानम् अहोरात्रयोरित्यहः रात्रयोः महिमानमपनिधाय देवान् अपनिधायेत्यपनिधाय देवानुपावर्तेतामेषः उपावर्तेतामित्युपावर्तेताम् एष वै वा अचः अचोर्णः वर्णो यच्छुक्लम् कृष्णाजिनस्यैषः कृष्णाजिनस्येति कृष्णाजिनस्य एष साम्नः साम्नो यत्कृष्णमुत्सामयोः रक्सामयोः शिल्पे रक्सामयोरित्युक्सामयोः शिल्पे स्थः शिल्पे इति शिल्पे स्थ इति इत्याह आहक्सामे रक्सामे एव रक्सामे इत्युक्सामे एव वा अवरुन्धे रुन्ध एषः एष वै वाह्नः अह्नो वर्णः वर्णो यच्छुक्लम् कृष्णाजिनस्यैषः कृष्णाजिनस्येति कृष्णाजिनस्य एष रात्र्या यत्कृष्णम् यदेव एनयोस्तत्र न्यक्तम् तत् न्यक्तमिति अक्तम् तदेव वा अवरुन्धे रुन्धे कृष्णाजिनेन दीक्षयति कृष्णाजिनेनेति कृष्णाजिनेन दीक्षयति ब्रह्मणो वै वा एतद्रूपम् यत्कृष्णाजिनम् ब्रह्मणा कृष्णाजिनमिति कृष्णाजिनम् ब्रह्मणैव एनम् दीक्षयति इमाम् धियगो शिक्षमानस्य देवेति इत्याह आह यथा यजुरेव यथा यजुरिति यथा यजुः एतद्गर्भः गर्भो वै वा एषः एष यद्दीक्षितः दीक्षित उल्बम् वासः प्रोर्णुते ऊर्णुते तस्माद् गर्भा
जायन्ते न पुरा सोमस्य क्रयादप अपोर्णवीता यत्पुरा सोमस्य क्रयादपोर्णवीता अपोर्णवीतगर्भाः अपोर्णवीतेत्यपा ऊर्णवीता गर्भाः प्रजानाम् परापातुकाः प्रजानामिति प्रजानाम् परापातुकाः स्युः परापातुका इति परापातुकाः स्युः क्रीते सोमे ऊर्णुते जायत एव तदथो अथो इत्यथो यथा वसीयागुंसम् प्रत्यपोर्णुते तादृक् प्रत्यपोर्णुत इति अपोर्णुते तादृगेव तदङ्गिरसः सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकम् यन्तो ऊर्जम् व्यभजन्त अभजन्त ततो अत्यशिष्यतेत्यति अशिष्यत ते शरा अभवन्नूर्ग ऊर्वै शरमयी मेखला शरमयीति शरमयी मेखला भवत्यूर्जमेव अवरुन्धे मध्यतः नह्यति मध्यत अस्मा ऊर्जम् दधाति तस्मान्मध्यतः मध्यत ऊर्जा भुञ्जत ऊर्ध्वम् वै पुरुषस्य नाभ्यै मेध्यमवाचीनम् यन्मध्यतः सन्नह्यति मेध्यम् सन्नह्यतीति सन्नह्यति मेध्यम् चैव अस्या मेध्यम् च व्यावर्तयतीन्द्रः व्यावर्तयतीति आवर्तयति इन्द्रो वृत्राय वज्रम् प्राहरत् अहरत्सः स त्रेधाव्यभवत् अभवत्स्भ्यः तृतीयम् रथस्तृतीयम् यूपः योपस्तृतीयम् अन्तःशरा अशीर्यन्त अन्तःशरा इत्यन्तः शराः
अशीर्यन्त ते शराः शरा अभवन् तच्छराणाम् शराणागम् शरत्वम् वज्रः शरत्वमिति शरात्वम् वज्रो वै शराः क्षुत् खलु वै मनुष्यस्य भ्रातव्यो शरमयी मेखला शरमयीति शरामयी मेखला भवति वज्रेणैव एव साक्षात् क्षुधम् साक्षादिति साक्षात् क्षुधम् भ्रातव्यम् मध्यतोप अपहते हते त्रिवृद्भवति त्रिवृद्वै वै प्राणस्त्रिवृतम् प्राण इति प्राणः त्रिवृतमेव त्रिवृतमिति त्रिवृतम् एव प्राणम् मध्यतः प्राणमिति प्राणम् मध्यतो यजमाने दधाति पृथ्वी भवति रज्जूनाम् व्यावृत्यै मेखलया व्यावृत्या इति आवृत्यै मेखलया यजमानम् दीक्षयति योक्त्रेण पत्नीम् मिथुनत्वाय यज्ञः मिथुनत्वायेति मिथुनात्वाय यज्ञो दक्षिणामभ्यध्यायते तागम् समभवत् तदिन्द्रः इन्द्रो अजायत् सः सोमन्यत अमन्यतयः यो वै वा इतो जनिष्यते सः स इदम् भविष्यतीति इति ताम् प्राविशत् तस्या इन्द्र अजायत सः सोमन्यत अमन्यतः यो वै मदितः इतो परः अपरो जनिष्यते सः स इदम् भविष्यतीति इति तस्या अनुमृश्य योनिम् अनुमृश्येत्यनुमृश्य योनिमा अच्छिनत्सा सा सूतवशा भवत् सूतवशेति सूतवशा अभवत् तत्सूतवशायै जन्म सूतवशाया इति सूतवशायै जन्मताम् हस्ते न्यवेष्टयत अवेष्टयत ताम् मृगेषु न्यदधात् सा कृष्णविषाणा भवत् कृष्णविषाणेति कृष्णविषाणा
अभवदिन्द्रस्य इन्द्रस्य योनिः योनिरसि असिमा मा हिगुंसीः हिगुंसीरिति इति कृष्णविषाणाम् कृष्णविषाणामिति कृष्णविषाणाम् प्रयच्छति यच्छति सयोनिमेव सयोनिमिति सा योनिम् एव यज्ञम् करोति सयोनिम् दक्षिणाम् सयोनिमिति सा योनिम् दक्षिणागुं सयोनिमिन्द्रम् सयोनिमिति सा योनिम् इन्द्रगुं सयोनित्वाय विष्यै सयोनित्वायेति सयोनित्वाय ऋष्यै त्वासु सस्यायै सुफलाभ्यः सुसस्याय इति सुसस्यायै सुपिप्पलाभ्य इति सुपिप्पलाभ्यः ओषधीभ्यः ओषधीभ्य इत्योषधीभ्यः इत्याह आह तस्मादोषधयः फलम् गृह्णन्ति यद्धस्तेन कण्डूयेत पामनम् भावुकाः प्रजाः पामनम् भावुका इति पामनम् भावुकाः प्रजास्युः प्रजा इति प्राजाः स्युर्यद् स्मयेत नग्नम् भावुकाः कृष्णविषाणयाः भावुका इति नग्नम् भावुकाः कृष्णविषाणया कण्डूयते कृष्णविषाणयेति कृष्णविषाणया कण्डूयते अपिगृह्य स्मयते अपिगृह्येत्यपिगृह्य स्मयते प्रजानाम् गोपीठाय प्रजानामिति प्राजानाम् गोपीठाय न पुरा दक्षिणाभ्यो नेतोः कृष्णविषाणामिति कृष्णविषाणाम् अवसृतेद्यत् यत्पुरा दक्षिणाभ्यो नेतोः कृष्णविषाणामवसृतेत् कृष्णविषाणामिति कृष्णविषाणाम् अवसृतेद्योनिः अवसृतेदित्यवसृतेत् योनिः प्रजानाम् परापातुकाः प्रजानामिति प्राजानाम् परापातुकाः स्यात् परापातुकेति परापातुका स्यान्नीतासु दक्षिणासु चात्वारे कृष्णविषाणामिति कृष्णविषाणाम् प्रास्यति अस्यति योनिर्वै यज्ञस्य चात्वालम् योनिः कृष्णविषाणायोनौ कृष्णविषाणेति कृष्णविषाणा योनावेव योनिम्
योनिम् दधाति दधाति यज्ञस्य स योनित्वाय स योनित्वायेति स योनित्वाय वाग्वै वै देवेभ्यः अपाक्रामत् यज्ञायातिष्ठमाना सा वनस्पतीन् प्राविशत् अविशत्सा सैषा एषा वनस्पतिषु वदति या दुन्दुभौ या तोनवे या वीणायां यद्दीक्षितदण्डम् प्रयच्छति दीक्षितदण्डमिति दीक्षितदण्डम् प्रयच्छति वाचम् प्रयच्छतीति प्रायच्छति वाचमेव अवरुन्धे रन्ध औदुम्बरो भवति भवत्योर्वै वा उदुम्बर ऊर्जमेव अवरुन्धे मुखेन संमितो भवति संमित इति संमितः भवति मुखत अस्मा ऊर्जम् दधाति तस्मात् मुखत ऊर्जा भुञ्जते क्रीते सोमे मैत्रावरुणाय दण्डम् मैत्रावरुणायेति मैत्रावरुणाय दण्डम् प्रयच्छति यच्छति मैत्रावरुणः मैत्रावरुणो हि मैत्रावरुण इति मैत्रावरुणः हि पुरस्तादृत्तिभ्यः वाचम् ऋत्विकेभ्यः वाचम् विभजतीति विभजति ऋत्विजो यजमाने प्रतिष्ठापयन्ति स्वाहा यज्ञम् मनसेति इत्याह मनसा हि पुरुषो यज्ञमभिगच्छति स्वाहा अभिगच्छतीत्यभिगच्छति स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् इत्याह आह द्यावा पृथिव्योर्हि द्यावा पृथिव्योरिति द्यावा पृथिव्योः हि यज्ञः स्वाहोरोह उरारन्तरिक्षादिति इत्याह अन्तरिक्षे हि यज्ञः स्वाहा यज्ञम् वातादा आरभे रभैति इत्याह अयम् वावा श्रियःकान्ताय कल्याणनिधयेऽर्थिनाम्
श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ॐ।